इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः ललितमोहनः तिवारी। मुख्या वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी गुजरातस्य भुज दाहोद नगरयोः विभिन्नानां विकासात्मक परियोजनानाम् उद्घाटनम् आधारशिला स्थापनं च अकरोत्। प्रधानमन्त्रिणा नरेन्द्र मोदिना स्वकीयस्य कार्यकालस्य 11 वर्षाणि पूरितानि सहैव स्थिरशासनविकासयोः युगस्य आरम्भोऽपि कृतः। केन्द्रीय शिक्षामन्त्रिणा धर्मेन्द्र प्रधानेन उक्तं यत् अस्मिन् शैक्षणिकवर्षे भारते प्रायः 15 वैदेशीयाः विश्वविद्यालयाः स्वपरिसरं स्थापयिष्यन्ति। दक्षिण पश्चिम प्रावृटागमनेन महाराष्ट्र कर्णाटक राज्ययोः च अनेकेषु भागेषु प्रचण्डवृष्टिः अभवत्। अपि च IPL इति 20-20 क्रिकेट क्रीडा स्पर्धा मालिकायाम् अद्य सायं जयपुरे पंजाब किंग्स मुम्बै इंडियन्स दलयोः मध्ये प्रतिस्पर्धा भविष्यति। वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी गुजरातस्य द्विदिवसीय यात्रावधौ अद्य भुजनगरे 450 कोटिरूप्यकाणां मूल्यस्य 33 परियोजनानाम् आधारशिलाम् अस्थापयत्। एतासु परियोजनासु कण्डलापोतपत्तन संरचना, सौर ऊर्जा, विद्युत सञ्चारः, मार्गनिर्माणः, भवन विकासः इत्यादि प्रमुखक्षेत्राणि सन्ति। प्रधानमन्त्री भुजनगरे भव्य मार्ग प्रदर्शनम् अपि करिष्यति। आकाशवाण्याः वार्ताहरः उक्तवान् यत् सिन्दूराभियानानन्तरं प्रधानमन्त्रिणः मोदिनः सीमावर्ती क्षेत्रस्य एषा प्रथमा यात्रा अस्ति। अद्य आरब्धाभिः परियोजनाभिः कच्छ, जामनगर, अमरेली, जूनागढ़, गिर सोमनाथ, अहमदाबाद, तापी, महिसागर चेति क्षेत्राणि लाभान्विताः भविष्यन्ति। प्रधानमन्त्री नरेन्द्र मोदी अद्य उक्तवान् यत् 1.4 अरब भारतीयाः एकीभूताः सन्ति, विकसितभारतस्य निर्माणे अथक कार्यं कुर्वन्ति। आत्मनिर्भरतायाः उपरि बलं प्रदत्तता श्रीमोदिना उक्तं यत् भारतं विकसितराष्ट्रं कर्तुं यत्किमपि आवश्यकं तत्सर्वं देशेव निर्मितं भवेत् इति आवश्यकम् अस्ति। गुजरातस्य दाहोदनगरे प्रायः 24,000 कोटिरूप्यकाणां बहुविध विकासपरियोजनानाम् आधारशिला स्थापनम् उद्घाटनं च कृत्वा श्रीमोदिना इदम् उक्तम्। आज देश निराशा के अंधकार से निकलकर विश्वास के उजाले में तिरंगा फहरा रहा है। साथियों, आज हम 140 करोड़ भारतीय मिलकर अपने देश को विकसित भारत बनाने के लिए जी जान से जुटे हैं। देश की तरक्की के लिए जो कुछ भी चाहिए वो हम भारत में ही बनाएं, ये आज के समय की मांग है। आन्तरिक निर्माणस्य वृद्धिमुद्धृत्य सः उक्तवान् यत् भारते निर्मिताः रेलमार्गघटकाः अधुना इंग्लैण्ड, फ्रांस, मैक्सिको, जर्मनी इत्यादिषु देशेषु निर्यातिताः भवन्ति। सः सूक्ष्म लघु मध्यमोद्यम संस्थानां यूनां च प्रशंसाम् अकरोत् यत् ते वृद्धिम् अग्रे सारयन्ति। सिन्दूराभियानस्य विषये प्रवदन् प्रधानमन्त्री मोदी अवदत् यत् एतत् केवलं सैन्यकार्यं न, अपितु भारतीयमूल्यानां भावनां च अभिव्यक्तिः अस्ति। ऑपरेशन सिंदूर सिर्फ एक सैन्य कार्यवाही नहीं है, ये हम भारतीयों के संस्कारों, हमारी भावनाओं की अभिव्यक्ति है। आतंक फैलाने वालों को सपने में भी सोचा नहीं होगा मोदी से मुकाबला करना कितना मुश्किल होता है। श्रीमोदिना राज्य सर्वकारस्य रेलादिक्षेत्र सम्बद्धाः विविधाः विकासपरियोजनाः अपि प्रारब्धाः। एतेषु वेरावल अहमदाबादयोः मध्ये वन्दे भारत एक्सप्रेस रेलयानानि, वलसाड दाहोद स्थानकयोः मध्ये एक्सप्रेस रेलयानानि च सन्ति। प्रधानमन्त्रित्वेन शपथग्रहणस्य 11 वर्षाणि पूर्णानि कृत्वा श्रीमोदी गुजरातेन राष्ट्रेण च तस्य उपरि स्थापितस्य विश्वासस्य स्मरणं कृतवान्। 26 मई का दिन है। साल 2014 में आज के ही दिन पहली बार मैंने प्रधानमंत्री के तौर पर शपथ ली थी। गुजरात के आप सभी के लोगों ने मुझे भरपूर आशीर्वाद दिया और बाद में देश के कोटि कोटि जनों ने भी मुझे आशीर्वाद देने में कोई कमी नहीं रखी। पूर्वं प्रधानमन्त्री मोदी दाहोदनगरे भारतीय रेलवे इत्यस्य लोकोमोटिव निर्माणसंयन्त्रस्य उद्घाटनं कृतवान्। प्रधानमन्त्री अद्य प्रातः द्विदिवसीय यात्रायां गुजरातनगरम् आगत्य 62,000 कोटिरूप्यकाणां विविध विकासकार्यक्रमाणाम् आरम्भः कृतवान्।
प्रधानमन्त्रिणः नरेन्द्रमोदिनः कार्यभारस्य अद्य 11 वर्षाणि पूरितानि। 14-20तमे वर्षे अस्मिन्नेव दिने श्रीमोदिना भारतस्य प्रधानमन्त्रित्वेन शपथग्रहणं कृतवान् आसीत्। एतेन देशस्य आधुनिक राजनीतिक इतिहासस्य एकं महत्वपूर्णं परिवर्तनम् अभवत्, यतः एतेन भारते गठबन्धनस्य राजनीतेः 30 वर्षाणां युगस्य समाप्तिः अभवत्, यत्र जनाः भाजपेति दलाय स्पष्टं निर्णायकं च जनादेशं प्रदत्तवन्तः। भारतीयानाम् ऐतिहासिकं जनादेशं सम्प्राप्य नरेन्द्रमोदी भारतस्य 14तमः प्रधानमन्त्रीरूपेण शपथं गृहीतवान्। अस्मिन्नेव दिने 14-20तमे वर्षे मई मासस्य 26 दिनाङ्के सायं राष्ट्रपतिभवनस्य प्राङ्गणे इतिहासे नूतनाध्यायस्य लेखनं जातम्। नरेन्द्रमोदिनी देशस्य जनाः एकं गतिशीलं निर्णायकं विकासप्रधानं च नेतारं पश्यन्ति, यः 1 कोटि भारतीयानां स्वप्नानाम् आकाङ्क्षाणां च आशाया रश्मिरूपेण उद्भूतः। मैं नरेंद्र दामोदर दास मोदी ईश्वर की शपथ लेता हूं कि मैं विधि द्वारा स्थापित भारत के संविधान के प्रति सच्ची श्रद्धा और निष्ठा रखूंगा। मैं भारत की प्रभुता और अखंडता का अक्षुण्ण रखूंगा। विकासे तस्य ध्यानं विस्तरेण दृष्टिः निर्धनानाम् अत्यन्तनिर्धनानां च जीवने गुणात्मकं परिवर्तनम् आनेतुं प्रयत्नः च नरेन्द्रमोदिनं देशस्य एकः लोकप्रिय नेतारूपेण विनिर्माति। श्रीमोदिनः प्रधानमन्त्रित्वेन कार्यभारग्रहणं सबका साथ सबका विकास सबका विश्वास सबका प्रयास इति मन्त्रेण सह विकासोन्मुखराजनीतेः आरम्भः आसीत्। विगतेषु 11 वर्षेषु देशे सर्वेषु क्षेत्रेषु महत्वपूर्णानि परिवर्तनानि दृष्टानि, नूतनः विश्वासः च प्राप्तः। सामान्यजनानां कृते आधारभूतसंरचनासु सुधारः, आधारभूतसंरचनानां संवर्धनम्, अर्थव्यवस्थां सुदृढीकरणं च आरभ्य वृत्त्यावसराणां सृजनं यावत् आन्तरिकसुरक्षां सुनिश्चित्य भारतस्य वैश्विकबिम्बं च वर्धयितुं नरेन्द्रमोदिनः नेतृत्वेन सम्पूर्णेऽपि विश्वे नूतनं परिचयं प्रदत्तम्। नीतिपक्षाघातस्य रिक्थं त्यक्त्वा भारतं विश्वस्य 4थं बृहत्तमम् अर्थव्यवस्था सञ्जातम्। सम्प्रति भारतं मोदिनः सशक्तनेतृत्वे 47-अधिक-2000तमवर्षपर्यन्तं विकसितराष्ट्रं भविष्यति इति आकाङ्क्षा अस्ति। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। केन्द्रीय शिक्षामन्त्रिणा धर्मेन्द्रप्रधानेन उक्तं यत् अस्मिन् शैक्षणिकवर्षे भारते प्रायः 15 वैदेशीयाः विश्वविद्यालयाः स्वपरिसरं स्थापयिष्यन्ति। सः अवदत् अस्मिन् विषये प्रशासनेन विदेशीयविश्वविद्यालयानाम् अनुमतिः प्रदत्ता अस्ति। अद्य नवदिल्ल्यां यूनाइटेड किंगडम देशस्य लिवरपूल विश्वविद्यालये आशयपत्रहस्तान्तरणसमारोहं सम्बोधयन् श्रीप्रधानेन एतत् प्रकाशितम्। सः एतां सहभागिताम् एकां प्रतीकात्मकरूपेण वर्णितवान् तथा च वैश्विक उच्चशिक्षायां भारतस्य विश्वसनीयसहभागित्वस्य भावं वर्णितवान्। वार्ताहरान् समबोधयन् मन्त्री अवदत् यत् लिवरपूल विश्वविद्यालयः आगामी वर्षात् आरभ्य कार्यं करिष्यति। सः सूचितवान् यत् ऑस्ट्रेलियादेशस्य 2 विश्वविद्यालयोः गुजरातनगरे शैक्षणिकसत्रं प्रारब्धम् अस्ति। भारतीय ऋतुविज्ञान विभागेन तटीयक्षेत्रेषु अतिवृष्टिः अनुमानितम् अस्ति। दक्षिण कर्णाटक, केरल, तमिलनाडु, पुद्दुचेरी चेत्येतेषु क्षेत्रेषु अतिवृष्टेः सम्भावना वर्तते। ऋतुविज्ञान विभागेन आगामी दिनद्वयोः दिल्ली, आन्ध्रप्रदेश, गुजरात, हरियाणा, चण्डीगढ़, हिमाचल प्रदेश, झारखण्ड, पञ्जाब, राजस्थान चेत्येतेषु राज्येषु अतिवृष्टेः तीव्रवायोः च अनुमानं प्रख्यापितम् अस्ति। स्टावेंजर नगरे अद्यारभ्य आरभ्यमाणे नॉर्वे शतरंज टूर्नामेंट इत्यस्याः प्रतिस्पर्धायाः प्रथमे चक्रे विश्वस्तरीय शतरंज क्रीडकः डी गुकेशः मैग्नस कार्लसन इत्यमुं सम्मुखीकरिष्यति। अपरतः नवोदितः अर्जुन एरिगेसी चीनस्य वेईई इत्यमुं सम्मुखीकरिष्यति। महिलावर्गे प्रथमे चक्रे कोनेरु हम्पी आर वैशाली चोभयोः मध्ये स्पर्धा भविष्यति। IPL इति 20-20 क्रिकेट क्रीडा स्पर्धा मालिकायाम् अद्य सायं जयपुरे पंजाब किंग्स मुम्बै इंडियन्स दलयोर्मध्ये क्रीडा भविष्यति। स्पर्धायाः आरम्भः सायं 7:30 भविष्यति इति वार्ताः।